वसुदेवाय नमः, आनन्दाय नमः, गोविन्दाय नमः, केशवाय नमः, माधव गोविन्द विष्णु मधुनाथ त्रिविक्रम श्रीधर शेष पद्मनाभ अमर शुक्लां वरदं विष्णु यशोधर्मजं प्रसन्नवदनं ध्यायति सर्वविघ्नप्रशान्तये। मम वाक्य समस्त दुर्दक्षय द्वारा श्री परमेश्वर प्रीत्यर्थं शुभश्रवणमूर्ति आद्य ब्रह्मणे द्वितीय वराते श्वेत वराकल्पे वयसमन्वन्तरे अष्टाविंशति मे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरे दक्षिणपादे शकाद्यस्मिन् व्यवहारिके प्रभाते षष्ठी संवत्सराणां पराभवनाम संवत्सरे दक्षिणायने वर्ष ऋतौ सिंहमासे कृष्णपक्षे प्रथमायां शुभतिथौ स्थिरवासरयुक्तायां पूर्वश्रोष्ठपदनक्षत्रयुक्तायां सुकर्मयोगयुक्तायां गोलोकरणयुक्तायां एवं गुणविशेषेण विशिष्टायां अस्यां प्रथमायां शुभं पुण्यतिथौ कौण्डिन्यगोत्र भविष्यानुराध नक्षत्र वृश्चिकराज चन्द्रसेन नामधेय धर्मपितृ समेधस्य मम यस्य यजमानस्य सकुटुम्बक्ष क्षेमस्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थं समस्तवधूतवशान्त्यर्थं धर्मार्थ काम मोक्ष सर्वविध फलपुरुषार्थ सिद्ध्यर्थं सिद्धित मनोरथ वाप्त्यर्थं श्री सत्यनारायण प्रीत्यर्थं सत्यनारायण प्रसादेन मनोवञ्चित सकल वैष्णव सिद्ध्यर्थं मित्राष्टिध्यानामङ्गल षोडशपुत्रां पूजां करिष्ये गणपते पञ्चलोक पूजाम् आदित्याय नवग्रह पूजाम् इन्द्रष्टिदिग्बल पूजां कलश पूजां करिष्ये। गणानाथ गणपतिं हवामहे कविं कवीनामुपस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पति आनशृण्वोदभिषेदसादं श्री महागणपति नमः ध्यायामि आवाहयामि महागणपति नमः समर्पयामि महागणपति नमः समर्पयामि महागणपति नमः समर्पयामि महागणपति नमः मधुपर्कं समर्पयामि महागणपते नमः। स्नानं समर्पयामि वस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं समर्पयामि अक्षां समर्पयामि पुष्पाणि समर्पयामि धूपदीपं निवेदयामि सर्वोपचार पूजां समर्पयामि। அடுத்து நவகிரக பூஜை। सूर्याय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। चन्द्राय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। अंगारकाय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। बुधाय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। बृहस्पतये नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। शुक्राय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। ब्रह्मणे नमः समर्पयामि शनीश्वराय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। राघवे नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। केशवाय नमः अर्घ्यं पुष्पाणि समर्पयामि। शिवाय नमः ब्रह्मणे नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। लक्ष्मी विष्णवे नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। ब्रह्मणे नमः शिवाय नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। लक्ष्मीये नमः समर्पयामि अर्घ्यं पुष्पाणि समर्पयामि। धूपदीपं निवेदयामि सर्वोपचार पूजां समर्पयामि। ஸோ இது பிள்ளையார் பூஜை நவகிரக பூஜை ஆகிடுது. அடுத்தது